तोन्विन्द्रं स्तवामेषानं वस्वस्वराजं राधसावर्तिषन्नः प्रस्तोषितवकाशचित्रवत्सामगीयमाणम् अतिराधसा जुगलतु आनो भरदक्षिणेनापि सुव्येण प्रमृश इन्द्रमाणो वसोन्निर्भाक्को उपक्रमस्व भरदृशदा दृष्टो जनानाम् अदा श्रेष्ठराजं ब्रह्मणां ब्रह्मणस्पदा शुत्पावाहुर्पिप्रदमं कवीणा नरते तृप्रियते किञ्चनारे महावर्गं मघवं चित्रवर्चा भगवते रुद्राय ॐ नमस्ते रुद्रमन्योदोषवे नमः नमस्ते अस्तु धन्वये बाहुभ्यग्रजन्दाभिजागणेः चामजं गर यथा नः सर्वं विज्जगदेक्ष्मकं समानासतो अध्यावाचते वक्ता प्रमोदेव्योऽभिषको हीतश्च सर्वाञ्च भयं सर्वाश्च यातु धान्यः सोमयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीळते अथो ये असत्वानो हन्तेभ्यो करं नमः प्रमुञ्च धन्वस्भयोरार्तियोर्जान याष्टते अस्तैषवपराता भगवपुता अनेकन्नस्येषवाभुरस्य जङ्गदिः याते हेतुरमीडष्टमहस्ते भवोपदे धनुः यास्मान् विश्वतस्मयक्ष्मया परिभुजा नमस्ते अस्त्वायुताय नादताय विष्णवे वाभ्यां मुदते नमो बाहुभ्यां तव धन्वने परिदे धन्वनो हेतिरस्मान् ऋणक्तु विश्वतः अथो ये स्तवारे अस्मन्निदेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय प्रेमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्चपदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः सस्मिञ्जराय द्विषीमते पथीनां पदये नमो केशायोपवेदिने पुष्टानां पदये नमो नमो भवस्य हेते जगदां पदये नमो नमो रुद्राय कलापिने क्षेत्राणां पदये नमो नमः सोदाय हन्त्याय वनानां पदये नमो नमो रोहिताय स्थपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय गच्छाणां पदये नमो नमो भवन्तय वारिवस्पदायुषधीनां पदये नमो नमः उच्चैर्घोषाय वन्दे देवतीनां पदये नमो नमः कृष्णवेदाय धावते सत्वनां पदये नमः परेगुं सर्वभूतानां तामिहोपह्वये श्रियम् ॐ श्री दिव्यपरिमळगन्धं धारयामि ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकवन्दनां मृत्योर्मक्षेयमामृतात् आवेतु संयुक्तं सर्वाभरणभोजनं सर्वालङ्कारमुख्या हे देवत्वं प्रतिगृह्यताम् हरिद्राचूर्णानि समर्पयामि कुङ्कुमं काञ्चनं दिव्यं कामिन्या कामदं कुङ्कुमेनार्जितं देवो मदशानं प्रयच्छ मे कुङ्कुमचूर्णानि समर्पयामि अक्षतान् दिव्यां तिलतुण्डलमिश्रितान् अर्पयामि महाभक्त्या प्रसीद परमेश्वर आलङ्करणार्थम् आभरणार्थं हरिद्रा कुङ्कुमचूर्ण संयुक्त कुसुमान्तान् समर्पयामि योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति इति पुष्पैः पूजयामि पुष्पमालिकान् धारयामि